ఓం శ్రీ గణేశాయ నమః. ఓం శ్రీ చంద్రశేఖరాష్టకం. చంద్రశేఖర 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 పాహి మాం. చంద్రశేఖర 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 రక్ష మాం. రత్నసానుశరాసనం రజతాద్రిశృంగనికేతనం शिञ्जनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदिशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः. पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातप पावकदग्धमन्मदविग्रहं भस्मदिग्धकळेबरं भवनासनं भवमव्ययं. चन्द्रशेखर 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 पाहि मां. चन्द्रशेखर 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 रक्ष मां. मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन पूजित गृसरोरुहं देवसिन्धुतरङ्गशीकरसिक्तशुभ्रचटाधरं यक्षराजसखं शुभगाक्षहरं भुजङ्गविभूषणं शैलराजसुतापरिश्रुतचारुवामकळेबरं क्षेलनीलगलं परिश्वधारिणं मृगधारिणं. चन्द्रशेखर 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 पाहि मां. चन्द्रशेखर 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 रक्ष मां. कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वर स्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं समनान्तकं भेषजं भवरोगिणामखिलापदमपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणं भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परमप्रमेयमनुत्तमं सोमवारिण भूहुताशन सोमपानिखिलाकृतिं विश्वसृष्टिविधायिनं पुनरेव पालन तत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूधसमन्वितं. चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः. मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठे स्नहितस्य मृत्युभयं भवेत्. पूर्णमायुरारोगतामखिलार्धसम्पदमादरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः. चन्द्रशेखर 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 पाहि मां. चन्द्रशेखर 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 रक्ष माम्. ॐ नमः शिवाय.